श्रीगुरुभ्यो नमः। हरि ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ह्रींकारकमलेन्दिरायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायं 22 सुदर्शन शशि। ओं नमः चण्डिकायै। व्यास उवाच श्रुत्वा सुतावाक्यमनिन्दितात्मा नृपांश गत्वा नृपतिर्जगात व्रजन्तु कामं शिवीराणि भूपाः श्वावा विवाहं किल संवितास्ये भक्ष्याणि पेयानि मयार्पितानि गृह्णन्तु सर्वे मयि सुप्रसन्नाः शोभाविकार्यं किल मण्डपेत्र समेत्य सर्वैरिह संविधेयं नायाति पुत्री किल मण्डपेत्र समेद्य किं भूतपयो पतयोऽत्र कामं प्रातः समावासे सुतां नयिष्ये गच्छन्तु तस्मात् चिविराणि भूपाः। न विग्रहो बुद्धिमतां निजाश्रिते कृपाविधेया सततं ह्यपत्ये विधायतां प्रातरिहानयिष्ये सुतां तु गच्छन्तु नृपाय तेष्टम् इच्छापणं वा परिचिन्त्य चित्ते प्रातः करिष्याम्यत संविवाहं सर्वैः समेत्यात्र नृपैः समेतैः स्वयंवरः सर्वमतेन कार्यः श्रुत्वा नृपास्ते अवितर्ततं विदित्वा वचो ययुस्वानि निकेतनानि विधाय पार्श्वे नगरस्य रक्षां चक्रुक्रिया मध्ये दिनोदिताश्च सुबाहुरप्यार्य जनैः समेतः चकार। सविष्टरं चाचमनीयमध्यं वस्त्रद्वयं कामतकुण्डले द्वे समर्प्य तस्मै विधिवन्नरेन्द्र ऐच्छत्सुधाधानमहीनसत्त्वः सोऽभ्यग्रहीत् सर्वमदीनचेताः शशामचिन्तातमनोरमायाः कन्यां सुकेशीं नित्यकन्यकासमां मेने तदात्मानमनुत्तमञ्च सुपूजितं भूषणवस्त्रधानैः वरोत्तमं तं सचिवास्तदानीं निन्युच्यते कौतुकमण्डपान्तः मुदान्विता वीतभयाश्च सर्वे समाप्तभूषां विधिवन्विधिज्ञाः स्त्रियञ्च तां राजसुतां सुयाने आरोपिनिन्युर्वर लाजा विसर्गं विधिवद्विधाय श्रुत्वा हुताशस्य प्रदक्षिणाञ्च तौ चक्रतुस्तत्र यथोचितं तत् सर्वं विधानं कुलकोत्रजातं शतद्वयं शाश्वयुजां रतानां सुभाषितं चापि सुरौघसंयुतां ददौ नृपेन्द्रस्तु सुदर्शनाय सुपूजितं पारिबर्हं विवाहे मदोत्कटान् हेमविभूषितां च गजान् गिरे शृङ्गसमानदेहान् शतं सपादं नृपसूनवेशौ तदावत प्रेमयुतौ नृपेन्द्रः दासीशतं काञ्चनभूषितं च करेणुकानां च शतं शुचार समर्पयामास वराय राजा विवाह। ददौ पुनर्वासगृहाणि तस्मै रम्याणि दीर्घाणि विचित्रितानि सिन्धूद्भवानां तुरगोत्तमानां मदात् सहस्रद्विदयं सुरम्यं क्रमेलकानां च शतत्रयं वै प्रत्यादिशत् भारभृतां सुचार शतद्वयं वै शकटोत्मानां तस्मै ददौ तान्यरसैः प्रपूरितं मनोरमां राजसुतां प्रणम्य जगादवाक्यं विहिताञ्जलिः पुरः दासोऽस्मि ते राजसुते वरिष्ठे तद्ब्रूहि यत्यस्तु मनोगतं ते तं चारुवाक्यं निजगाद सापि स्वस्तस्तु ते भूपकुलस्य वृद्धिः सम्मानिताहं मम सून
अहोति चित्रं नृपतेश्चरित्रं परं पवित्रं तव किं वदामि यत्पृष्ठराज्याय सुताय मेध्य दत्ता त्वया पूज्य सुता वरिष्ठा वनादिवासाय किलादनाय पित्रा विहीनाय विसैन्यकाय सर्वानिमान् भूमिपतिं विहाय फलाशनायार्थविवर्जिताय समानवित्तेतकुले बले च ददाति पुत्रीं नृपतेश्च भूयः न कोऽपि मे भूपसुतोऽर्थहीने गुणान्वितां रूपवतीं च दद्यात् वैरं तु सर्वैः सह संविधाय नृपैः वरिष्ठैः फलसंयुतैश्च सुदर्शनायात सुतार्पिता मे किं वर्णये धैर्य नो चेदर्थं प्रतिगृह्य छात्र सुतान्वितो राज्यफलानि पुङ्क्ष्व विहाय वाराणसीका निवासां वने पुरावासमतो नमो मेस्ति नृपास्तु सन्ध्ये वर्षान्विता वै गत्वा करिष्ये प्रथमं तु सान्त्वनं ततः परं द्वाव परावुभायौ नो चेत् ततो युद्धमहं करिष्ये जया जयो दैववसौ तथापि धर्मे जयो नैव कृतेप्य धर्मे तेषां किल धर्मवतां नृपाणां कथं भविष्यद्यनुचिन्तितं वै आकर्ण्य तद्भाषितमर्थवच्च जगादमावाक्यं हितकारकं तं मनोरमा विसर्जयास्मान्निजसत्त्वगन्तुं शिवं भवानी तव संविधास्यति न कापि चिन्ता मम भूप वर्तते सञ्चिन्तयन्त्या परमाम्बिकां वै तोषागता विविधवाक्यपदैरसालैः अन्योन्यभाषणपादैरमृतोपमैश्च भ्रातर्नृपसमाधिगम्य कृतं विवाहं रोषान्विता न करपाह्यकथास्ततोषुः अद्यैव तं नृपकलङ्गरतरञ्च हत्वा पालं तथैव किल तं न विवाहयोग्यं गृह्णीमतां शशिकलां नृपते च लक्ष्मीं लज्जामवाप्य ससद्वकथं व्रजेम शृण्वन्तु तुर्यनिनदां किल वाद्यमा एवं वदत्सु नृपतिष्वतकन्यकायाः कृत्वा विवाहविधिमप्रतिमप्रभावः भूपान् निमन्त्रयितुमोषु जगाम राजा काशीपति स्वसुहृदैः प्रतितप्रभावैः आगच्छन्तं च तं दृष्ट्वा नृपा काशीपतिं तदा नोचु किञ्चिदपि क्रोधान् मौनमादाय संस्थिताः स गत्वा प्रणीत्याः कृताञ्जलिरभाषत आगन्तव्यं नृपैः सर्वैः भोजनार्थं गृहे मम कन्ययासौ वृतो भूपः किं करोमि हिताहितं भवद्भिस्तु शमः कार्यो महान्तो हि दयालवः तन्निशम्य वचस्तस्य नृपा क्रोधपरिप्लुताः प्रत्युर्भुक्तमस्माभिः सुबाहुरपि तच्छ्रुत्वा जगाम शङ्कितो गृहं किं करिष्यति संविघ्नाः क्रोधयुक्ता नृपोत्तमाः गते तस्मिन् महीपालाः चकृच्च समयं पुनः हृद्वा मार्गं गृहीष्यामः कन्यां हत्वा सुदर्शनं केचनोचु किमस्माकं हन्त तेन नृपेण वै दृष्ट्वा तु कौतुकं सर्वं गमिष्यामो यथा गतम् इत्युक्त्वा ते नृपा सर्वे मार्गम् आक्रम्य संस्थिताः चकारोत्तरकार्याणि सुबाहुस्वगृहं गतः इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे सुदर्शनशशिकलायोर्विवाहवर्णनं नाम द्वाविंशोऽध्यायः। ओं श्रीजगदम्बार्पणम् अस्तु।